श्री वेङ्कटेशाष्टकम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निधुरस्य शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सला। गोविन्दो गोपतिः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षतः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महीभर्ता भूधरः पुरुषोत्तमा षोडपुत्र प्रियः शान्तो ब्रह्मादीनं वरप्रदा। श्रीनिधिः सर्वभूतानां भयक्रुद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरिवासः श्रीनिवासः श्रियं प्रतिः भूतावासो गिरिवासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं सर्वदेवा कवचं सर्वदेवा शिखामणिः। इतीदं कीर्तिदं यस्य विष्णोरमिता तेजसः त्रिकालयः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पिपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगात्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। यद्यधिष्ठितमं लोके तत्तत्प्राप्नोति संशयः। ऐश्वर्यं राजसम्मानं मुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नॄणां सर्वमङ्गलाकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामि पुष्करिणी तीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेश्वराष्टकं सम्पूर्णम्।